नारायणीयम् दशकम् 72 मोक्षाब्दी रागम् कंसोदनारदगिरा प्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयस् सहि कान्तिनेयम् आहूय कार्मुगमगच् चलदो भवन्तम् आनेतुमेन महिनोत् अहिनादशायिन् अक्रूर एष भवतङ्क्री परशिराय त्वद्दर्शनाक्षममनाः क्षितिबालभीत्या तस्याज्ञयैव पुनरी शिदुमुत्यतस्त्वाम् आनन्दबारमदिपूरी तरं बबारः सोऽयं रदेन सुकृती भवतो निवासं कश्चन्मनोरथकनां स्वयिदार्यमानान् आस्वादयन्मुहुरपाय भयेन दैवं सम्प्रार्थयन्पदि न किञ्चि दभि व्यजानात् त्रक्ष्यामि वेदशदगीत गदिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते सकलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय सभवन् मयमेव मार्गम् भूयक्रमादभिविशन् भवतं क्रिभूतं बृन्दावनं हरविरिञ्च सुराभिवन्त्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवा पनभङ्गजाक्ष पश्यन्नवन्तदभवत् हृदि स्थलानि पांसुष्ववेष्टदभवत् चरणाङ्गिदेषु किं ब्रूमहे बहुजना हितदाभिजादाः एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्ण रसायनानि पश्यन् प्रमोदसरिदेवेकी लोह्यमानो कश्चन् भवद्भवनसन् निधिमन्वयासीत् तावत्तदर्श पशुदोह विलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमक्रज वन्दमन्तः ब्रह्मानुभूतिरससिन्धु मिवोत्वमन्दं सायन्तनाप्लवविशेष विविक्तगात्रौ त्वौपीदनीलरुचिरां परलोभनीयौ नादिप्रभञ्जधृतभूषण चारुवेशौ मन्दस्मितार्त्रवदनौ सयुवां ददर्श दूरात्रदासमवरुह्य नमन्तमेनम् उत्ताप्य भक्तकुलमौलि मदोपकुहन् हर्षान्मिदाक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोद गृहं निनेय नन्देन सागममिता धरमर्चयित्वा तं यादवं तदुदिदां निशमय्य वार्तां गोपेषु भूपतिनिदेश कदां निवेद्य नाना कदापिरिहदेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रब गागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूर्दो विलम्बत इति प्रमदाभिरुच्चैः आशङ्गितो निशिमरुत् पुरनादपायाः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।